First, I'm going to tell 3 Bhagavad Gita slokas. Guru Brahma, Guru Vishnu, Guru Deva, Maheshwaraha, Guru Sakshat Parabrahma, Tasmai Shri Gurave Namaha. Yahenam Vidyantaram, Yachenam Manyate Hatam, Abhatav na Vijanito, Nayam Hannina Hanyate. न जायते मीयते वा कदाचित् नायं भूत्वा भवितवामभूया अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वासांसि जीर्णानि यथा विहाय नवानि कृतनाति नरोपराणि तथा शरीराणि विनाय जीर्णानि हन्यानि संयाति नवानि देहि नैनं छिन्दति शस्त्राणि नैनं दहति पावकः न चैनं क्लेद्यन्त्याहो न शोषति मारुतः. धन्यवाद.